ॐ श्रीसङ्कटनाशनगणेशस्तोत्रं नारदो उवाच प्रणम्या शिरसादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरेन्नित्यं मायुक्कामात्तसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजं च धूम्रवर्णं तदाष्टमं नवमं फालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम् द्वादशैतानि नामानि त्रिसंध्यं यः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यातिलभते विद्यां धनात्तिलभते धनं पुत्रातिलभते पुत्रान् मोक्षात्तिलभते गतिं जपेत् गणपतिस्तोत्रं षट्भिर्मासैफलं लभेत् संवत्सरेण सिद्धिं च लभतेनात्र संशयः अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्यात् भवेत् सर्व गणेशस्य प्रसादतः इति श्रीनारदपुराणे सङ्कटनाशनगणेशस्तोत्रं सम्पूर्णम्